നമസ്തേ പ്രിയ പ്രേക്ഷകാः അത്ര ശ്രീമദ വേദവ്യാസേന വിരചിതായാः ശ്രീമദ് ഭഗവദ്ഗീതായാः ധ്യാനയോഗമിതി षष्ठतम अध्यायात् समुद्धृतः चतुश्चत्वारिंशत्तम श्लोकः अहमत्र पठामि। पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माधिवर्तते। अतः श्लोकस्य पदच्छेदः पूर्वाभ्यासेन तेन एव ह्रियते हि अवशः अपि सः जिज्ञासुः अपि योगस्य शब्दब्रह्म अधिवर्तते। अनन्तरम् अन्वयः तेन पूर्वाभ्यासेन एव अवशः अपि सः ह्रियते योगस्य जिज्ञासुः अपि योगब्रह्म अधिवर्तते। अन्ते सारांशश्च पूर्वजन्माभ्यासबलात् सः अवशः अपि योगसाधनाविषयेषु आकृष्टः भविष्यति। योगमार्गेच्छुरपि सः शब्दब्रह्मवेदमपि अतिक्रामति इति श्लोकस्य आशयः। धन्यवादः।